नमः। ओं गां धैताय नमः। ओं गां चतुर्पुराय नमः। ओं गां चतुर्मुखपद्मनूतनाय नमः। ओं गां चतुर्मुखदेवताय नमः। ओं गां अन्यदेवताय नमः। ओं गां फुलेमदनसुताय वर्धनोदनाय नमः। ओं गां सुभिक्षवर्धनोदनाय नमः। ओं गां सुन्दरवदनोदनाय नमः। ओं गां सुन्दरदेवताय नमः। ओं गां सुदूतनाय नमः। ओं गां धन्यदेवताय नमः। ओं गां धन्याप्तिवर्धनोदनाय नमः। ओं गां धनधान्यसम्बुदोदनाय नमः। ओं गां सकलदोष निवारण सदोग पुण्योदनाय नमः। ओं गां फुलेमदनसुताय वर्धनोदनाय नमः। ओं गां सुभिक्षाप्तिवर्धनोदनाय नमः। ओं गां एकनयाय नमः। ओं गां एकनायकाय नमः। ओं गां एकपत्योद्वर्धनोदनाय नमः। ओं गां पत्रप्रबोधकाय नमः। ओं गां वक्त्रदेवताय नमः। ओं गां हृदयधरोदनाय नमः। ओं गां मनोदगाधनाय नमः। ओं गां मातृलयाय नमः। ओं गां सदोषनिवारण।